दिव्यसंभ्रमं द्विजृम्भमत्यदुत्कटोत्रदैत्यकुम्भगुम्भिनिन्नर्गलाट्टहासनिस्पृहाष्टदिग्गजार्पटि युगान्तिमान्तमत्कृतान्तरिकृतान्तकं भजे ओम शोम लक्ष्मी नारसिंहाय जयत्ववक्रविक्रमक्रमक्रमक्रियाहरं स्फुरस्सहस्रविस्फुलिङ्गभास्करप्रभाग्रसद्धगद्धगद्धगल्लसन् महद्भ्रमस्तुदर्शनोन्मधे भविस्वरूपरुद्धवत्कृपानुसिंहमा दरिद्रदेवि दुष्टिदृष्टिदुःखदुर्भरं हरं नवग्रहोग्रवक्रदोषणादिव्याधिनिग्रहं परौषधादिमन्त्रयन्त्रतन्त्रकृत्रिमं हरम् अकालमृत्युमृत्युमुग्रमूर्तिणं भजे जयत्ववक्रविक्रमक्रमक्रमक्रियाहरं स्फुरस्सहस्रविस्फुलिङ्गभास्करप्रभाग्रसद्धगद्धगद्धगल्लसन् महद्भ्रमस्तुदर्शनोन्मधे भविस्वरूपरुद्धवत्कृपा रसामृतम् विवक्षवक्षराक्षसाक्षमाक्षरूक्षवीक्षणं सराक्षयत्कृपाकटाक्षलक्ष्मलक्ष्मीवक्षसं विचक्षणं विलक्षणं प्रतीक्षणं परीक्षणं परीक्षदीक्ष रक्षदीक्ष साक्षिणं क्षमं भजे अपूर्वशौर्यधैर्यवीर्यदुर्निवार्यदुर्गमं नकार्यकृद्धनार्यगर्वपर्वतप्रहर्यत् प्रचार्य सर्वनिर्वहस्तुपर्यवर्यपर्विणं सदार्यकार्यभार्यवृद्धुदारवर्यणं भजे प्रपत्तिनार्द्रनाभनाभिवन्दनप्रदक्षिणानदानाङ्गवाङ्मनस्मरज्जपस्तुवद्गदा अश्रुपूरणर्धपूर्णभक्तिपारवस्यदा सकृत्क्रियाचरद्धवत्कृपानुसिंहरक्षमा कराळवक्त्रकर्कशोग्रवज्रलं श्रमुज्ज्वलं कुठारखड्गकुण्डरोमराङ्कुशोल्लखायुध महद्धयूध भग्नसञ्चलज्ञदा सटालकं जगत्प्रमुच्चिताट्टहास चक्रवर्तिणं भजे कराळवक्त्रकर्कशोग्रवज्रलं समुज्ज्वलं कुठारखड्गकुण्डरोमराङ्कुशोल्लखायुधं महद्रयूध भग्नसञ्चलज्ञदा सटालकं जगत्प्रमुच्चिताट्टहास चक्रवर्तिणं भजे नवग्रहावमृत्युगण्डवास्तुरोगवृश्चिकाग्निबाणवाग्निकाननाग्निशत्रुमण्डल प्रवाह क्षुत्पिपासदुःखतस्करप्रयोगदुष्प्रमादसङ्कटा सदा नृसिंह रक्ष मां प्रभो वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युर्नमाम्यहम् श्रीरमाकुशग्रभासि कुङ्कुमाङ्गिग्रोरसं पावनाङ्घ्रिसारसं सदा दयासुधारसं कुन्दशुभ्रसारदारविन्दचन्द्रसुन्दरं सिंहशैलमन्दिरं नृसिंहदेवमात्मये पापपाशमोचनं विरोचनेन्दुलोचनं भाललोचनादिदेवसन्नुतं महोन्नतं शेषदल्पशायिनं मनोरथप्रदायिनं सिंहशैलमन्दिरं नृसिंहदेवमात्मये सञ्चलस्तटाजटाभिन्नल्मेघसन्दलं धैरवारवाटहासभेदिदामिह्रोदरं दीनलोकसादरं धराभरं झटाधरं सिंहशैलमन्दिरं नृसिंहदेवमात्मये शाकिनी पिशाचि घोरढाकिनी भयङ्करं ब्रह्मराक्षसं यदाक्षयङ्करं शिवङ्करं देवदासुहृत्तमं दिवाकरं सुधाकरं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये मत्स्यकूर्मक्रोडनारसिंहवामनाकृतिं भार्गवं रघुद्वहं प्रलम्भगर्पराभवं बुद्धकल्किविग्रहं जगत्विरोधिनिग्रहं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये धारुणीवधूर्णी गृहीतवापवल्लभं नन्दगोष्ठवल्लभासदामनोग्धवल्लभं मायिनां विशारदं भवाम्बुदारिपारदं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये मोहतापहारणं गदारधङ्गधारिणं श्रीमनोविहारिणं विदेश्वचोर्निवारिणं राणवेन्द्रवैरिणं दबोधनेष्टकारिणं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये रामसत्कविप्रणीतवेददष्टकाशिवं देवसारसङ्ग्रहं मनोग्रपादसन्तकं जल्पितां निरन्तरं समस्तकामपूरकं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये उग्रं
రుద్రం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యోర్మృత్యుర్నమామ్యహం. ఓం లక్ష్మీనరసింహాయ స్వాహా. లక్ష్మీనారాయణ జ్వాలాహో విలమాలోలక్రోడహాకారం చ భార్గవం యోగానందఛత్రవడః పాతు మాం నవమూర్తయే. ఓం శ్రౌం